ओम वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः बलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्मादिवो मे अस्तु सदाशिवो सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो वृत्वा अत्यतिष्ठदशाङ्गुलम् पुरुष एवेदकं सर्वं यद्भूतं यश्च भव्यम् उदामृतत्वस्येषानः यदन्नेनाधिरोहति एतावानस्य महिमा अतोऽज्यायागुश्चपूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि